राजजा मनोहराय मामकाभीष्टदाय महितमङ्गलम् कोशलेशाय मन्दहासदा सपोषणाय वारणादिविनुतसज्जराय मङ्गलम् चारुमेघरूपाय चन्दनादिसर्पिताय हारसकटशोभिताय भूरिमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदृशदेहाय चारुमङ्गलम् दैवकीसुपुत्राय देवदेवोत्तमाय भावजातबृहराय भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय अण्डजावाहनाय अतुलमङ्गलम् विमलरूपाय विदितवेदान्तवेद्याय सुमुखचित्तकामिताय शुभ्रमङ्गलम् रामदासाय मृदुलहृदयकमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् सीतारामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम् महितमङ्गलं कर्पूरं मङ्गलं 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 रामचन्द्राय महनीयगुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसामोहनरूपाय पुण्यश्लोकाय मङ्गलं मङ्गलाशासनपरे मताचार्यपुरोगमे सर्वैश्च पूर्वै आचार्यै सत्कृतायास्तु मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने सुभद्राबलभद्राय जगन्नाथाय मङ्गलम् कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् कान्ताय कल्याणनिधये निधये निधान् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते श्रीमन्नारायणि नमो